जल प्रवाह पावितस्थले खलेवलम्ब्य लम्बितामुजङ्गमुखमालिकाण्डमट्टमट्ट मन्निनादमट्टमर्वयुच्चकारचण्डताण्डवम् तनोत्तर शिव शिवम् अद्यं वयं सप्तमी कक्षा छात्राः एकं लघु नाटकं कुर्मः। नाटकस्य नामः संकल्पः सिद्धिदायकः। पार्वती वांटेड शिवा आस हर हस्बैंड। शी वांट्स टू डू पेनेंस। शी इन्फॉर्म्ड हर मदर मेना। बिकेम वरीड। रिंगी शेदा एयर मेना। पार्वती निरंजना बैजू। विजया गायत्री पीएस Vadu, Bhavana K.S. and Shiva Suraj. Parvati Shivam Padi Rubena Avamchit. Edartha Sa Tabasyam Kartum Echit. Sa Sogiya Manoradam Matre Navedayit. Tak Siddhu Madha Mena Chindagula Abhavat. Vaste Manishidaha Devadaha Grihameva Sandhi. तवः कठिनं भवति। तव शरीरं शुकोमणं वर्तते। गृहेव वस। अत्रैव तवाभिलाषं सबलं भविष्यति। अम्बा तादृशः अभिलाषः तु तपसा एव पूर्णः भविष्यति। अन्यदा तादृशं पदिं कथं प्राप्स्यामि। अहं तपः एव चरिष्यामि इति मम सङ्कल्पः। पुत्री त्वमेव मे जीवनाभिलाषः। सत्यं परम् मम मनः लक्ष्यप्राप्तुम् आङ्गुलितं वर्तते। सिद्धिं प्राप्य पुनः तवैव शरणमागमिष्यामि। अद्यैव विजया साधुं गौरीशिखरं गच्छामि। पार्वती मनसा वजसा कर्मणा च तपः एव तपति स्म। कदाचित् रात्रि स्तण्डिले कदाचित् शिलायां स्वपीदि स्म। एकदा विजयम् अवदत्। सगी तवः प्रभावात् हिंस्रपशवोऽपि तव सगायः जातः। पञ्चाग्निव्रतमपि त्वम् अधपः। पुनरपि तवः अभिलाषः न पूर्णः अभवत्। अयि विजये किं न जानासि? मनसि कदापि धैर्यं न परित्यजति। अपि च मनोरथानाम् अदितिः नास्ति। त्वं वेदम् अधीतवति, यज्ञं संवादवति। तवः कारणं जगति तव प्रसिद्धिः। अपर्णा इति नाम्ना अभि त्वं प्रदीदः। पुनरभि तपसः फलं नैव दृश्यते। अयि यादृहृदे कथं तं चिन्तिता? वडु स्वागतं ते, उपविशतु भवान्। इयं मे सगी पार्वती। शिवं प्राप्तुं अत्र तपः करोति। हे तपसिनी, किं क्रियार्थं पूजोपकरणं वर्तते? स्नानार्थं जलं सुलभं, भोजनार्थं फलं वर्तते। त्वं तु जानासि एव शरीरमाद्यं खलु धर्मसाधनम्। किमर्थं तपः तपसि शिवाय? आम्, तस्मै एव तपः तपति। पार्वती, सत्यमेव त्वं शिवं पदिमिच्छति? नान्मा अशिवः अन्यदा अशिवः श्मशाने वसति। यस्य त्रीणि नेत्राणि वसनव्याघ्रचर्मः अङ्गरागः चिदाभस्मः परिजनश्च भूतगणाः, किं त्वमेव शिवं पदिमिच्छति? अरे वाचाला अपसरा, जगति न कोऽपि शिवस्य यथार्थं स्वरूपं जानाति। यदा त्वमसि तदैव वदसि। सखि चल, यः निन्दां करोति सः तु पापभाक् भवति, एव यः शृणोति सोऽपि पापभाक् भवति। पार्वती प्रीतोऽस्मि तव सङ्कल्पेन। अद्य प्रभृति अहं तव तपोभि क्रीतदासोऽस्मि। ॐ शिवोऽहम्। ॐ शिवोऽहम् रुद्रनामं भजेऽहम्।